ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिये वरवरदा सर्वजनमे भस्मानयस्व ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिये वरवरदा सर्वजनमे भस्मानयस्व ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिये वरवरदा सर्वजनमे भस्मानयस्व ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिये वरवरदा सर्वजनमे भस्मानयस्व नमः आस्येष्णाय शाश्वताय च संसृष्टं धर्मव्यं समाकृतस्मभ्यां दत्तां वर्णस्य मन्युः भयं ददाना वृधेषु शत्रवः पराजितासो अपरलियन्तां खेम खेम हरिमर्कड़मर्कड़ाय स्वाहा ओम ह्रीं यं ह्रीं भूं भूंकार नभोरुपवन्नभोरुपालकः ओंकारमय ओंकार ओंकारात्मा सनातनः हरिं स्वाहा ओम नमो आश्वेष्णाय च सुरधाय च संसृष्टं धर्मभयं समाकृतस्मभ्यां दत्तां वर्णस्य मन्युः भयं ददाना वृधेषु शत्रवः पराजितासो अपरलियन्तां खेम खेम हरिमर्कड़मर्कड़ाय स्वाहा ओम ह्रीं यं ह्रीं ब्रह्म ब्रह्मयो ब्रह्मज्ञानी ब्रह्मसुरभितो कवीशकविनाथस्य कविनाथस्य बालकः हरिं स्वाहा नमः आश्वेष्णाय शाश्वताय च संसृष्टं धर्मव्यं समाकृतस्मभ्यां दत्तां वर्णस्य मन्युः भयं ददाना वृधे शत्रवः पराजितासो अपरलियन्तां खेम खेम हरिमर्कड़मर्कड़ाय स्वाहा ओम ह्रीं यं ह्रीं कविनाथः प्रियकालः कविनाथस्य गतः कविनाथसुकर्ता कपुर्ता कवीश्वर हरिं स्वाहा नमः आश्वेष्णाय शाश्वताय च संसृष्टं धर्मव्यं समाकृतस्मभ्यां दत्तां वर्णस्य मन्युः प्रियं ददाना वृधे शत्रवः पराजितासो अपरलियन्तां खेम खेम हरिमर्कड़मर्कड़ाय स्वाहा ओम ह्रीं यं ह्रीं कविजयवनदाता जाकिमूर्ति कपिर्वृतः कालात्मा कालरूपिचा कालकालस्तु कालभुक्को ह्रीं स्वाहा ओम नमो आश्वेष्णाय शाश्वताय च संसृष्टं धर्मव्यं समाकृतस्मभ्यां दत्तां वर्णस्य मन्युः प्रियं ददाना वृधे शत्रवः पराजितासो अपरलियन्तां खेम खेम हरिमर्कड़मर्कड़ाय स्वाहा ओम ह्रीं यं ह्रीं कालज्ञानी कालकर्ता कालहानि कलानिधि प्रियकर्ता कलानिधि समप्रभा हरिं स्वाहा नमः आश्वेष्णाय शाश्वताय च संसृष्टं धर्मव्यं समाकृतस्मभ्यां दत्तां वर्णस्य मन्युः उभयेददाना ओम संतुष्टं धर्मव्यं समाकृतस्मभ्यां दत्तां वर्णस्य मन्युः प्रियं ददाना वृधे शत्रवः पराजितासो अपरलियन्तां खेम खेम हरिमर्कड़मर्कड़ाय स्वाहा ओम ह्रीं यं ह्रीं कलापी कलपात जाकी शत्रदा किसामदे कमलावती प्रियः काकुस्वर गुणकुलपालकः हरिं स्वाहा ओम नमः आश्वेष्णाय शाश्वताय च संसृष्टं धर्मव्यं समाकृतस्मभ्यां दत्तां वर्णस्य मन्युः प्रियं ददाना वृधे शत्रवः पराजितासो अपरलियन्तां खेम खेम हरिमर्कड़मर्कड़ाय स्वाहा ओम ह्रीं यं ह्रीं कुलभर्ता कुलत्राता कुलचारपारायणः काश्यपाक्लादकगदंसीकृमृतां हरिं स्वाहा नमः आश्वेष्णाय शाश्वताय च संसृष्टं धर्मव्यं समाकृतस्मभ्यां दत्तां वर्णस्य मन्युः प्रियं ददाना वृधे शत्रवः पराजितासो अपरलियन्तां खेम खेम हरिमर्कड़मर्कड़ाय स्वाहा ओम ह्रीं यं ह्रीं कृष्णः कृष्णस्तुते कृष्ण कृष्णरूपमहात्मान् कृष्णवेत्ता कृष्णभर्ता कवीन कुर्तवान् कविहिरिं स्वाहा ओम नमः आश्वेष्णाय शाश्वताय च संसृष्टं धर्मव्यं समाकृतस्मभ्यां दत्तां वर्णस्य मन्युः प्रियं ददाना वृधे शत्रवः पराजितासो अपरलियन्तां खेम खेम हरिमर्कड़मर्कड़ाय स्वाहा ओम ह्रीं यं ह्रीं कालरातिः कुबेरस्य कुबेरवडबालकः कुबेरधनदाता जाकौसल्यानन्दजीवनः हरिं स्वाहा नमः आश्वेष्णाय शाश्वताय च संसृष्टं धर्मव्यं समाकृतस्मभ्यां दत्तां वर्णस्य मन्युः प्रियं ददाना वृधे शत्रवः पराजितासो अपरलियन्तां खेम खेम हरिमर्कड़मर्कड़ाय स्वाहा ओम ह्रीं यं ह्रीं कौसलेषु प्रीकेतुः कपाली कम्पालकः कारुण्यकृष्णारूपः करुणानदिविग्रहः हरिं स्वाहा ओम नमः आश्वेष्णाय शाश्वताय च संसृष्टं धर्मव्यं समाकृतस्मभ्यां दत्तां वर्णस्य मन्युः प्रियं ददाना वृधे शत्रवः पराजितासो अपरलियन्तां खेम खेम हरिमर्कड़मर्कड़ाय स्वाहा ओम ह्रीं यं ह्रीं कारुण्यकर्ता दाता जाकविः काव्यकृतान्तकः कूर्मः कूर्मतिः कूर्मर्ता कूर्मस्य प्रभवान् हरिं स्वाहा ओम नमः आश्वेष्णाय शाश्वताय च संसृष्टं धर्मव्यं समाकृतस्मभ्यां दत्तां वर्णस्य मन्युः प्रियं ददाना वृधे शत्रवः पराजितासो अपरलियन्तां खेम खेम हरिमर्कड़मर्कड़ाय स्वाहा ओम ह्रीं यं ह्रीं कुकुटकुडाक्पालकुञ्जमकमलान्नः कुञ्जरः आगलवः केकनाथ कल्पजीवनः हरिं स्वाहा नमः आश्वेष्णाय शाश्वताय च संसृष्टं धर्मव्यं समाकृतस्मभ्यां दत्तां वर्णस्य मन्युः प्रियं ददाना वृधे शत्रवः पराजितासो अपरलियन्तां खेम खेम हरिमर्कड़मर्कड़ाय स्वाहा ओम ह्रीं यं ह्रीं कल्पा भवानी कल्पः कल्पत्रता कल्पबोधकः कलभः कलहस्तस्य कम्बकम्पति सदा हरिं स्वाहा नमः आश्वेष्णाय शाश्वताय च संसृष्टं धर्मव्यं समाकृतस्मभ्यां दत्तां वर्णस्य मन्युः प्रियं ददाना वृधे शत्रवः पराजितासो अपरलियन्तां खेम खेम हरिमर्कड़मर्कड़ाय स्वाहा ओम ह्रीं यं ह्रीं कर्मणप्रदक्रमागमनी कलापवान् कमलासनस्य वन्दस्य कमलासनभुजगः हरिं स्वाहा नमः आश्वेष्णाय शाश्वताय च संसृष्टं धर्मव्यं समाकृतस्मभ्यां दत्तां वर्णस्य मन्युः प्रियं ददाना वृधे शत्रवः पराजितासो अपरलियन्तां खेम खेम हरि
हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं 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 कमलासन सेविता कमलासनमर्दः कमलासन प्रीकमुः कमुकुण्ठोभि कामदुःखोरीं स्वाहा नम आस्तेस्नाय ससुरधाय च संसृष्टं धर्मं समाकृष्मभ्यां दत्तां वृणत्यमन्योः भियं ददाना वृधेश्चत्रवः पराजितासो अपरणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं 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 किञ्जल कुरुभि किञ्जलकः किञ्जलका विनिवासकः गगनाद प्रियकट्की गगनाद प्रहारकारीं स्वाहा ओम नमः आस्तेष्णाय ससुरधाय च संसृष्टं धर्मं समाकृष्मभ्यां दत्तां वृणत्यमन्योः भियं ददाना वृधेश्चत्रवः पराजितासो अपरणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं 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 गगनाद सुभज्जस्या गगनाद प्रबोधकः गगनाद सुभज्जस्या कृतवंशी गणान्तकः हरिं स्वाहा नमः आस्तेष्णाय ससुरधाय च संसृष्टं धर्मं समाकृष्मभ्यां दत्तां वृणत्यमन्योः भियं ददाना वृधेश्चत्रवः पराजितासो अपरणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं करारविरिबन्धुश्च करार जीवन सदा खड्गास्तः खड्गधनः खड्गनीच खड्गमहारीं स्वाहा ओम संसृष्टम ओम नमस्तेष्णाय ससुरदाय च संसृष्टम धर्मं समाकृष्मभ्यां दत्तां वृणत्यमन्योः भियं ददाना वृधेश्चत्रवः पराजितासो अपरणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं कञ्जिरप्रियकञ्जः कञ्जित्रताकमूर्तवान् केचरकेचरदाता केचरात्मा करारजित्वरीं स्वाहा ओम नमः आस्तेष्णाय ससुरधाय च संसृष्टं धर्मं समाकृष्मभ्यां दत्तां वृणत्यमन्योः भियं ददाना वृधेश्चत्रवः पराजितासो अपरणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं कञ्जिरपतिः पुच्छः कञ्जिरडेविञ्जरः कच्चोतबन्धुः कच्चोतः कच्चोतः प्रियसदा ह्रीं स्वाहा ओम नमः आस्तेष्णाय ससुरधाय च संसृष्टं धर्मं समाकृष्मभ्यां दत्तां वृणत्यमन्योः भियं ददाना वृधेश्चत्रवः पराजितासो अपरणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं गरुत्मान् गरुडोगप्यो गरुत्मान् गरुवारकः गर्विष्ठो गर्भर्ता च गर्भगर्भणासकः हरिं स्वाहा ओम नमः शेषनाय ससुरधाय च संसृष्टं धर्मं समाकृष्मभ्यां दत्तां वृणत्यमन्योः भियं ददाना वृधेश्चत्रवः पराजितासो प्रणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं गर्भो गुणप्रियो गुणो गुणसेवी गुणानुदः गणत्राता गणरजो गणन्त प्रियो गुणे ह्रीं स्वाहा नमः आस्तेष्णाय ससुरधाय च संसृष्टं धर्मं समाकृष्मभ्यां दत्तां वृणत्यमन्योः भियं ददाना वृधेश्चत्रवः पराजितासो अपरणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं गणेशो गणपातो जागणरूपो गणप्रियः गम्भीरोदगणाकारो गरिमा गरिमप्रदः हरिं स्वाहा ओम नमः आस्तेष्णाय ससुरधाय च संसृष्टं धर्मं समाकृष्मभ्यां दत्तां वृणत्यमन्योः भियं ददाना वृधेश्चत्रवः पराजितासो अपरणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं गणरक्षो गणरो गणतो गणसेवितः गवेशो गणदात्ता गच्छिता गणाधिपहारिं स्वाहा ओम नमः आस्तेष्णाय ससुरधाय च संसृष्टं धर्मं समाकृष्मभ्यां दत्तां वृणत्यमन्योः भियं ददाना वृधेश्चत्रवः पराजितासो अपरणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं गन्धमादनहर्ताय गन्धमादनभुजगः गन्धमादनसेविता गन्धमादनरूपधृतोरीं स्वाहा नमः आस्तेष्णाय ससुरधाय च संसृष्टं धर्मं समाकृष्मभ्यां दत्तां वृणत्यमन्योः भियं ददाना वृधेश्चत्रवः पराजितासो अपरणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं गुरु गुरुप्रियो गुरो गुरुसेव्यो गुरुनोत्रः गुरु गीता गुरो गीता गीता विद्या गुरोर्गुरु हरिं स्वाहा नमः आस्तेष्णाय ससुरधाय च संसृष्टं धर्मं समाकृष्मभ्यां दत्तां वृणत्यमन्योः भियं ददाना वृधेश्चत्रवः पराजितासो अपरणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं गुरुप्रियो गितरतो गितज्ञो गितवानवे गायत्र्या जप घोषो घोष्ठदिनोद घोष्ठवारीं स्वाहा ओम नमः आस्तेष्णाय ससुरधाय च संसृष्टं धर्मं समाकृष्मभ्यां दत्तां वृणत्यमन्योः भियं ददाना वृधेश्चत्रवः पराजितासो अपरणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं गोपालो गोपधगुष्टो गोपी वल्लभोत्सरः गोपी जनपरिबन्धो गन्धवो गन्धपूजिकः हरिं स्वाहा नमः आस्तेष्णाय ससुरधाय च संसृष्टं धर्मं समाकृष्मभ्यां दत्तां वृणत्यमन्योः भियं ददाना वृधेश्चत्रवः पराजितासो अपरणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं गोष्पति गुरुद्वारासो गोविन्दो गोविन्दगः गोवर्धनधरो गर्भो गोवर्धनप्रपूजिकः हरिं स्वाहा नमः आस्तेष्णाय ससुरधाय च संसृष्टं धर्मं समाकृष्मभ्यां दत्तां वृणत्यमन्योः भियं ददाना वृधेश्चत्रवः पराजितासो अपरणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं गन्धर्वो गन्धर्वो गन्धर्वाणं धनन्दितः गदाधरो गुप्तोगदियो विजयकेश्वरः हरिं स्वाहा नमः आस्तेष्णाय ससुरधाय च संसृष्टं धर्मं समाकृष्मभ्यां दत्तां वृणत्यमन्योः भियं ददाना वृधेश्चत्रवः पराजितासो अपरणीतां खें खें हरिमर्कटमर्कटाय स्वाहा
ओम ह्रीं यम ह्रीं गिरिजाभुजगोगीचा गिर्वाणी गोष्पति सुधा गिरि गिरि प्रियो ग्रभो ग्रभो ग्रभवासकारीं स्वाहा नम आश्चेष्णाय चासुरधाय च संसृष्टं धर्मव्युम समाकृष्मभ्यां दत्तां वृणस्य मन्युः प्रियं ददाना प्रदेशत्रभावराजितासो प्रणीयन्तां खेम खेम हरिमर्कणमर्कणाय स्वाहा ओम ह्रीं यम ह्रीं गभस्थिग्रासको ग्रासो ग्रासदाता गृहेश्वरः गृहे गृहेशवो ग्रहो ग्रहदोष विनाशनहरिं स्वाहा नमस्येष्णाय च सुरदाय च संसृष्टं धर्मव्युम समाकृष्मभ्यां दत्तां वृणस्य मन्युः प्रियं ददानावृतेश्चित्रभावराजितासो प्रणीयन्तां खेम खेम हरिमर्कणमर्कणाय स्वाहा ओम ह्रीं यं ह्रीं ग्रहारूढो ग्रहपति ग्रहणो ग्रहणाधिपः गोलोकयोगवेक्षस्यागवाक्षो मोक्षदायकः हरिं स्वाहा नमस्येष्णाय च सुरदाय च संसृष्टं धर्मव्युम समाकृष्मभ्यां दत्तां वृणस्य मन्युः प्रियं ददानावृतेश्चित्रभावराजितासो प्रणीयन्तां खेम खेम हरिमर्कणमर्कणाय स्वाहा ओम ह्रीं यं ह्रीं गणोगं यो गणेतदा गरुडजलवः गेहो गे प्रदोगं यो गेतगानपारायणः हरिं स्वाहा नमस्येष्णाय च सुरदाय च संसृष्टं धर्मव्युम समाकृष्मभ्यां दत्तां वृणस्य मन्युः प्रियं ददानावृतेश्चित्रभः पराजितासो प्रणीयन्तां खेम खेम हरिमर्कणमर्कणाय स्वाहा ओम ह्रीं यं ह्रीं गहरो गहरत्रणो गर्गो गर्गाश्रीप्रदः गर्ग प्रियो गर्गतो गौतमो गौतम प्रधारिं स्वाहा नम आश्चेष्णाय च सुरदाय च संसृष्टं धर्मव्युम समाकृष्मभ्यां दत्तां वृणस्य मन्युः प्रियं ददानावृतेश्चित्रभः पराजितासो प्रणीयन्तां खेम खेम हरिमर्कणमर्कणाय स्वाहा ओम ह्रीं यं ह्रीं गंगाश्रायी गयानदो गयावण्णप्रदायिकः गौतमी तीर्थचारी च गौतमी तीर्थपूजिकः हरिं स्वाहा नमस्येष्णाय च सुरदाय च संसृष्टं धर्मव्युम समाकृष्मभ्यां दत्तां वृणस्य मन्युः प्रियं ददानावृतेश्चित्रभः पराजितासो प्रणीयन्तां खेम खेम हरिमर्कणमर्कणाय स्वाहा ओम ह्रीं यं ह्रीं गणेत्रो गणदाता गणतो गणकारकः गणाङ्गो गदघो घोरो घोर्रूपी गणप्रदाहरिं स्वाहा नम आश्चेष्णाय च सुरदाय च संसृष्टं धर्मव्युम समाकृष्मभ्यां दत्तां वृणस्य मन्युः प्रियं ददानावृतेश्चित्रभः पराजितासो प्रणीयन्तां खेम खेम हरिमर्कणमर्कणाय स्वाहा ओम ह्रीं यं ह्रीं घोरदंष्टो घोरनको घोरगादिगणेत्रः घोरराक्षसगादी च घोररूपीयदर्पः हरिं स्वाहा ओम नमः श्रेष्ठाय च सुरदाय च संसृष्टं धर्मव्युम समाकृष्मभ्यां दत्तां वृणस्य मन्युः प्रियं ददानावृतेश्चित्रभः पराजितासो प्रणीयन्तां खेम खेम हरिमर्कणमर्कणाय स्वाहा ओम ह्रीं यं ह्रीं गर्मो गर्मो प्रदस्य वा गर्मरूपी गणाग्रह गणध्वनुतो घण्टावच्च प्रियो गुणाग्रह हरिं स्वाहा नमः श्रेष्ठाय च सुरदाय च संसृष्टं धर्मव्युम समाकृष्मभ्यां दत्तां वृणस्य मन्युः प्रियं ददानावृतेश्चित्रभः पराजितासो प्रणीयन्तां खेम खेम हरिमर्कणमर्कणाय स्वाहा ओम ह्रीं यं ह्रीं घो गण सुर्णो गृणो गृणतोमनालय जकारोज प्रदोजन्तो चन्द्र गोमोदमोदकः हरिं स्वाहा नमः आश्चेष्णाय च सुरदाय च संसृष्टं धर्मव्युम समाकृष्मभ्यां दत्तां वृणस्य मन्युः प्रियं ददानावृतेषु शत्रवः पराजितासो प्रणीयन्तां खेम खेम हरिमर्कणमर्कणाय स्वाहा ओम ह्रीं यं ह्रीं चंद्र रूपचंद्र चंद्रात्मा चंद्रपूजिकः चंद्र प्रेमचंद्र बिंबचामर परिचंचलहारिं स्वाहा ओम नमः श्रेष्ठाय च सुरदाय च संसृष्टं धर्मव्युम समाकृष्मभ्यां दत्तां वृणस्य मन्युः प्रियं ददानावृतेश्चित्रभः पराजितासो प्रणीयन्तां खेम खेम हरिमर्कणमर्कणाय स्वाहा ओम ह्रीं यं ह्रीं चंद्रवक्र जगोरट्टा चंद्रनेत्र चतुर्भुजः चंचलात्मा जलचामी चलत्वनिर्लोचनः हरिं स्वाहा नमः आश्चेष्णाय च सुरदाय च संसृष्टं धर्मव्युम समाकृष्मभ्यां दत्तां वृणस्य मन्युः प्रियं ददानावृतेश्चित्रभः पराजितासो प्रणीयन्तां खेम खेम हरिमर्कणमर्कणाय स्वाहा ओम ह्रीं यं ह्रीं चिद्रूपी चन्द्रपाणश्च चलचित्रचितार्चितः चिदानंद चित्रा चैत्र वंशपालकः हरिं स्वाहा नमः आश्चेष्णाय च सुरदाय च संसृष्टं धर्मव्युम समाकृष्मभ्यां दत्तां वृणस्य मन्युः प्रियं ददानावृतेश्चित्रभः पराजितासो प्रणीयन्तां खेम खेम हरिमर्कणमर्कणाय स्वाहा ओम ह्रीं यं ह्रीं चत्र चित्रचित्री चतुर्डुपी चदांजितः चलः चलदचित्रा चन्नघाती चपाग्रह हरिं स्वाहा नमः आश्चेष्णाय च सुरदाय च संसृष्टं धर्मव्युम समाकृष्मभ्यां दत्तां वृणस्य मन्युः प्रियं ददानावृतेषु शत्रवः पराजितासो अपरिणीयन्तां खेम खेम हरिमर्कणमर्कणाय स्वाहा ओम ह्रीं यं ह्रीं चित्मुरुपी चित्महारी चली चलतुरस्तुदा छायाकर ज्योति चंदा जन्म विद्या विनोदकः हरिं स्वाहा ओम नमः श्रेष्ठाय च सुरदाय च संसृष्टं धर्मव्युम समाकृष्मभ्यां दत्तां वृणस्य मन्युः प्रियं ददानावृतेश्चित्रभः पराजितासो प्रणीयन्तां खेम खेम हरिमर्कणमर्कणाय स्वाहा ओम ह्रीं यं ह्रीं चन्नाराती चन्नबाबा चन्दवार्णवागः चन्दचित्रणः चर्मैच्यमी हरिं स्वाहा ओम नमः आश्चेष्णाय च सुरदाय च संसृष्टं धर्मव्युम समाकृष्मभ्यां दत्तां वृणस्य मन्युः प्रियं ददानावृतेश्चित्रभः पराजितासो अपरिणीयन्तां खेम खेम हरिमर्कणमर्कणाय स्वाहा ओम ह्रीं यं ह्रीं
क्षमाकारः क्षमावन्तः क्षमापति प्रभुजः चलगादि चित्रहारी चित्रान्वेषणपालकः ह्रीं स्वाहा नमस्ते स्नाय सुरधाय च संसुष्टं धर्मव्यं समाकृष्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददानावृधे चत्रभः पराजितासो अपरहिंतां खें खें हरिमर्कटमर्कटाय स्वाहा ॐ ह्रीं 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 जनो जनार्दनो जिता जितारी जितसंग्रह जितमूर्जरादितो जनार्दन प्रचोदयः ह्रीं स्वाहा ओम नमः चेतनाय सुरधाय च संसुष्टं धर्मव्यं समाकृष्मभ्यां दत्तां वर्णत्यमन्योः भीयं ददाना वृधे क्षत्रवः पराजितासो बलहीनतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं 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 जयितो जयकर्ता जयपाद जयप्रियः जितेन्द्रियो जितारति जितेन्द्र प्रचोदयः ह्रीं स्वाहा ओम नमः चेतनाय सुरधाय च संसुष्टं धर्मव्यं समाकृष्मभ्यां दत्तां वर्णत्यमन्योः भीयं ददाना वृधे क्षत्रवः पराजितासो बलहीनतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं जगदानंद दाता जा जगदानंद कारकः जगत मंजो जगत जीवो जगता उपकारकः ह्रीं स्वाहा ओम नमः शेषनाय सुरधाय च संसृष्टं धर्मव्यं समाकृष्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधे चत्रवः पराजितासो उपरहिंतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं जगदाता जगद्दाता जगद्धारी जगद्बीजो जगत्पदा जगत्पति प्रियो जिष्णुरक्षकः ह्रीं स्वाहा नमः शेषनाय सुरधाय च संसृष्टं धर्मव्यं समाकृष्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधे चत्रवः पराजितासो उपरहिंतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं जिष्णु वंजो जिष्णु भुजो जिष्णु ऊर्ध्वूर्धः जिष्णु प्रियो जिष्णुतो जिष्णु लोकाभिभाषकः ह्रीं स्वाहा नमः शेषनाय सुरधाय च संसृष्टं धर्मव्यं समाकृष्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधे चत्रवः पराजितासो बलहीनतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं जयो जय प्रियो जायो न जायको जयजाड्यः ये प्रयोजनानंदो जनतो जनजीवन हरिं स्वाहा ओम नमः शेषनाय सुरधाय च संसृष्टं धर्मव्यं समाकृष्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधे चत्रवः पराजितासो उपलहीनतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं ध्यानंदो जपुष्पलभो जभुजगः जड्घर्ता जड्जदाता जड्जकर्ता जडप्रिय हरिं स्वाहा नमः शेषनाय सुरधाय च संसृष्टं धर्मव्यं समाकृष्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधे क्षत्रवः पराजितासो उपलहीनतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं जगन्नेता जगन्नाथो जगदीशो जनेश्वरः जगन्मङ्गलतो जीवो जगत्पावनपावनः ह्रीं स्वाहा नमः शेषनाय सुरधाय च संसृष्टं धर्मव्यं समाकृष्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधे क्षत्रवः पराजितासो उपलहीनतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं जगत्प्राणो जानकीपतिपुत्रः जानकीपतिपूज्यश्च जानकीपतिसेवकः ह्रीं स्वाहा नमः शेषनाय सुरधाय च संसृष्टं धर्मव्यं समाकृष्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधे चत्रवः पराजितासो उपलहीनतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं जानकी शोकारी च जानकी दुःखभञ्जनः यजुर्वेदोजिर्भक्तायुपाठ प्रियवती ह्रीं स्वाहा नमः शेषनाय सुरधाय च संसृष्टं धर्मव्यं समाकृष्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधे चत्रवः पराजितासो उपलहीनतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं जिष्णुरतो जिष्णुदाता जिष्णुविनाशनः जिष्णु जिष्णुपातादो जिष्णुराक्षसघातकः ह्रीं स्वाहा ओम नमः शेषनाय सुरधाय च संसृष्टं धर्मव्यं समाकृष्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधे चत्रवः पराजितासो बलहीनतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं जितिनामगृहिण्यश्च जितिनां मृदायकः जिञ्जुरो जुजो नमो जिञ्जुवादृशेवितः ह्रीं स्वाहा नमः शेषनाय सुरधाय च संसृष्टं धर्मव्यं समाकृष्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधे चत्रवः पराजितासो बलहीनतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं जिल्लेरस्त्रोणतो विर्णोणतुदः टकारादश्चकारान्दस्तवनस्तप्रपूजकः ह्रीं स्वाहा नमः शेषनाय सुरधाय च संसृष्टं धर्मव्यं समाकृष्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधे चत्रवः पराजितासो उपलहीनतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं टिट्टिभ टिट्टिभर्ता टिट्टिभ प्रियवत्सरः टकारवर्णमिलिय टकारार्णववासितः ह्रीं स्वाहा नमः शेषनाय सुरधाय च संसृष्टं धर्मव्यं समाकृष्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधे क्षत्रवः पराजितासो उपलहीनतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं डकारवेरणतडकारवडदर्शः नमरत्मनुतोडङ्कोडङ्किनी प्रणहारकारीं स्वाहा
नव आश्चेष्णाय चासुरधाय च संसृष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो वियं ददानावृते चत्रवः राजितासोपलीन्तां हेम केम हरिमर्कटमर्कटाय स्व ओं ह्रीं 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 डाकिनीवर्कदाता जाडाकिनी विनाशनः निन्यमर्दनकृता जाडिम्बो डिम्बातिरेतनः ह्रीं स्व नव आश्चेष्णाय चासुरधाय च संसृष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो वियं ददानावृते चत्रवः राजितासोपलीन्तां हेम केम हरिमर्कटमर्कटाय स्व ओं ह्रीं ह्रीं ढक्काडक्कानो वज्रक महोत्सव नाम चोणम तोरणमंड स्याण सेव्यो न प्रभुजगारीं स्व ओम नमः आश्चेष्णाय सुहृदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो भियं ददाना वृधे चत्रवः पराजिता सोपरहिन्तां हेम केम हरिमर्कटमर्कटाय स्व ओम ह्रीं ह्रीं तंत्री तंत्रप्रीस्तर्व तंत्रयित् तंत्रवागः तंत्रभूज तंत्रर्दा तंत्रविद्या विशारदः ह्रीं स्व नमः आश्चेष्णाय सुहृदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो वियं ददाना वृधे चत्रवः पराजिता सोपरहिन्तां खेम खेम हरिमर्कटमर्कटाय स्व ओं ह्रीं ह्रीं तंत्र मंत्र जी तंत्रधारक तंत्रवार्गः तंत्रवित्ता तंत्रहर्ता तंत्रयंत्र वरप्रदः ह्रीं स्व ओं नमो आश्चेष्णाय चतुर्धाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो वियं ददाना वृधे चत्रवः पराजिता सोपरहिन्तां खेम खेम हरिमर्कटमर्कटाय स्व ओं ह्रीं ह्रीं तंत्रदाता च तंत्रव तंत्रदायकः तत्वदाता च तत्वज्ञ तत्व प्रकाशकः ह्रीं स्व नम आश्चेष्णाय सुहृदाय च नम आश्चेष्णाय सुहृदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो वियं ददाना वृधे चत्रवः पराजिता सोपरहिन्तां खेम खेम हरिमर्कटमर्कटाय स्व ओं ह्रीं ह्रीं तंद्राजितवनतलातलिवासकः तपस्तव प्रियस्तापि श्रेयस्तापि तत्पदि ह्रीं स्व नम आश्चेष्णाय सुहृदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो वियं ददाना वृधे चत्रवः पराजिता सोपरहिन्तां खेम खेम हरिमर्कटमर्कटाय स्व ओं ह्रीं ह्रीं तपस्वी तपोज्ञाता तपदा उपकारकः तपस्तपस्तापि तपदा तपहारकः ह्रीं स्व नम आश्चेष्णाय सुहृदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो भियं ददाना वृधे चत्रवः पराजिता सोपरहिन्तां खेम खेम हरिमर्कटमर्कटाय स्व ओं ह्रीं ह्रीं तपसिद्धि तपो बुद्धे तपोनिधि तपो प्रभुः तीर्थ तीर्थरता तीर्थवासेतु तीर्थदः ह्रीं स्व नम आश्चेष्णाय सुहृदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो भियं ददाना वृधे चत्रवः पराजिता सोपरहिन्तां खेम खेम हरिमर्कटमर्कटाय स्व ओं ह्रीं ह्रीं तीर्थगुरुत स्वामी तीर्थ विरोधकः तीर्थसेवी तीर्थपति तीर्थव्रतपरायणः ह्रीं स्व नम आश्चेष्णाय सुहृदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो वियं ददाना वृधे चत्रवः पराजिता सोपरहिन्तां खेम खेम हरिमर्कटमर्कटाय स्व ओं ह्रीं ह्रीं त्रिदोष त्रिनेत्रस्य त्रिनेत्रपरिपालकः त्रिनेत्रपरितस्य त्रिनेत्रपरिपूजकः ह्रीं स्व नम आश्चेष्णाय सुहृदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो वियं ददाना वृधे चत्रवः पराजिता सोपरहिन्तां खेम खेम हरिमर्कटमर्कटाय स्व ओं ह्रीं ह्रीं त्रिविक्रम त्रिभादुत्वा सुरनिस्तारनिस्मः तमोरूपी तमोदं सीतं सत्समगातकः ह्रीं स्व ओं नमः आश्चेष्णाय सुहृदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो वियं ददाना वृधे चत्रवः पराजिता सोपरहिन्तां खेम खेम हरिमर्कटमर्कटाय स्व ओं ह्रीं ह्रीं तमोक्ताम्रा तमोमलि तमोन्दकः तमोक्ताम्रा ताम्रोषधि गुणप्रदः ह्रीं स्व ओं नमो तमो ओं नमः आश्चेष्णाय सुहृदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो वियं ददाना वृधे चत्रवः पराजिता सोपरहिन्तां खेम खेम हरिमर्कटमर्कटाय स्व ओं ह्रीं ह्रीं तैजस तैजसामूर्ति तैजस प्रतिपालकः तरुण तर्कविद्या च तर्कशास्त्र विशारदः ह्रीं स्व नम आश्चेष्णाय सुहृदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो भियं ददाना वृधेषु शत्रवः पराजिता सोपरहिन्तां खेम खेम हरिमर्कटमर्कटाय स्व ओं ह्रीं ह्रीं दिविङ्गल तत्त्वकर्ता तत्त्वदाता च तत्त्ववित्तो तत्त्वदर्शी तत्त्वगामी तत्त्वमुक्तत्वानः ह्रीं स्व नम आश्चेष्णाय सुहृदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो भियं ददाना वृधे चत्रवः पराजिता सोपरहिन्तां खेम खेम हरिमर्कटमर्कटाय स्व ओं ह्रीं ह्रीं त्रिदिवं त्रिदिवस्य त्रिकालसिद्धमिश्रः स्थाणुप्रियस्थाणुः सर्वतो बीजवासकः ह्रीं स्व नम आश्चेष्णाय सुहृदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो भियं ददाना वृधे चत्रवः पराजिता सोपरहिन्तां खेम खेम हरिमर्कटमर्कटाय स्व ओं ह्रीं ह्रीं दया सिन्ध्यार्वो दयावरः दयामूर्तिः तदा दयादानपरायणः ह्रीं स्व ओं नमः आश्चेष्णाय सुहृदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्तामृतमन्यो भियं ददाना वृधे चत्रवः पराजिता सोपरहिन्तां खेम खेम हरि
हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं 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 देवेशो देवतो देवो देवराजादिबालकः दीनमन्दिरधता दीनोद्धरण दिव्यदृक्कोरीं स्वाहा ओम संतुष्टं धर्मव्यो नमः चेतनाय जासुरदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्ताम्बरणत्यमन्यो ह्रीं ददानावृते चत्रवः पराजितासो प्रणीतां कें कें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं दिव्यदिहो दिव्यरूपो दिव्यासन विकासकः दीर्घसो दीर्घमुच्चो दीर्घसूत्रो दीर्घमुक्कोरीं स्वाहा नमः चेतनाय जासुरदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्ताम्बरणत्यमन्यो ह्रीं ददानावृते चत्रवः पराजितासो प्रणीतां कें कें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं दीर्घदर्शे दूरदर्शे दीर्घबाहुस्त दीर्घवः दानवारी दरिद्रारी दैत्यारी दस्युभञ्जनः हरिं स्वाहा ओम नमः चेतनाय जासुरदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्ताम्बरणत्यमन्यो ह्रीं ददानावृते चत्रवः पराजितासो प्रणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं धूष्टी दण्डी दण्डधरो दण्डो दण्डप्रदायकः दामोदर प्रियो दत्तात्रेय पूजन तत्प्रहारीं स्वाहा नमो चेतनाय जासुरदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्ताम्बरणत्यमन्यो ह्रीं ददानावृते चत्रवः पराजितासो प्रणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं दीर्घदर्शे दूरदर्शे धर्मी धर्मति द्रात्रो विनाशकः धर्मो धर्मादिभो धर्मी धर्मशास्त्रपरायणः हरिं स्वाहा ओम नमः चेष्टाय जासुरदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्ताम्बरणत्यमन्यो ह्रीं ददानावृते चत्रवः पराजितासो प्रणीतां कें कें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं धर्मात्मा धर्मनेता च धर्मधारकः धर्मध्वजो धर्ममूर्ति धर्मराजश्चत्रासकः हरिं स्वाहा नमः चेष्टाय जासुरदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्ताम्बरणत्यमन्यो ह्रीं ददानावृते चत्रवः पराजितासो प्रणीतां कें कें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं दाता जीवोदनो धरतो धर्मोदने दानदात्रणकर्ता च धनपति प्रतिपालकः हरिं स्वाहा नमः चेतनाय जासुरदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्ताम्बरणत्यमन्यो ह्रीं ददानावृते चत्रवः पराजितासो प्रणीतां कें कें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं धरणीधर प्रियोधर्मे धरुष्पान् धर्मार्गः ओम स्वाहा ओम नमः चेतनाय जासुरदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्ताम्बरणत्यमन्यो ह्रीं ददानावृते चत्रवः पराजितासो प्रणीतां कें कें हरिमर्कटाय स्वाहा ओम ह्रीं ह्रीं धात्रे प्रदाता जातात्रे प्रतिपूजिका दात्रात्मा धराणतो धराणद प्रबोधकः हरिं स्वाहा नमः चेतनाय जासुरदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्ताम्बरणत्यमन्यो ह्रीं ददानावृते चत्रवः पराजितासो प्रणीतां कें कें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं धर्मिष्ठो धर्मकेतुश्च धवलो धवलप्रियः धवलाप्रभासिता दिनतो दिनपूर्णे स्वाहा ओम नमः चेष्टाय जासुरदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्ताम्बरणत्यमन्यो ह्रीं ददानावृते चत्रवः पराजितासो प्रणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं ध्वनिरूपो ध्वनिप्राणो ध्वनिधर्मप्रबोधकः धर्माध्यक्षो ज्योतिपुरो धातुरो धीविरोधकः हरिं स्वाहा नमः चेष्टाय जासुरदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्ताम्बरणत्यमन्यो ह्रीं ददानावृते चत्रवः पराजितासो प्रणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं नारायणो नरोणिता नदीसो नर वानरः नदी संक्रमणो नाट्यो नाट्यवित्ता नरप्रियः हरिं स्वाहा नमः चेतनाय जासुरदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्ताम्बरणत्यमन्यो ह्रीं ददानावृते चत्रवः पराजितासो प्रणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं नारायणात्मको नन्दी नन्दी भृङ्गिगणाधिपः नन्दिकेश्वरो हरमाज नन्दिकेश्वर पूजकः हरिं स्वाहा नमः चेतनाय जासुरदाय च संसृष्टं धर्मव्यं समाकृष्मभ्यां दत्ताम्बरणत्यमन्यो ह्रीं ददानावृते चत्रवः पराजितासो प्रणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं नरसिंहो नटो नर्मीनकृद्विशारदः नकायुधो नलोनीलो नलनीलप्रबोधकः हरिं स्वाहा ओम नमः चेष्टाय जासुरदाय च संसृष्टं धर्मव्यं समाकृष्मभ्यां दत्ताम्बरणत्यमन्यो ह्रीं ददानावृते चत्रवः पराजितासो प्रणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं नमोद्वारपुराधारो नमोद्वारपुराधरः नर नारायण सुचो नगनाथ महेश्वरः हरिं स्वाहा ओम संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्ताम्बरणत्यमन्यो ह्रीं ददानावृते चत्रवः पराजितासो प्रणीतां खें खें हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं नगदुष्ट्रायुधो नित्यो निराकारो निरञ्जनः निष्कलङ्को निर्वज्यो निर्मलो निर्मोणकः हरिं स्वाहा ओम संतुष्टं नमः चेष्टाय जासुरदाय च संतुष्टं धर्मव्यं समाकृष्मभ्यां दत्ताम्बरणत्यमन्यो ह्रीं ददानावृते चत्रवः पराजितासो प्रणीतां
खेम केम हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं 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 नगरग्रमबलश्च निरन्तरनागारिभः न कन्याभिधुंसीनाकारि प्रीनाग्रहरीं स्वाहा नमः चेष्णाय सहस्रुताय च संसृष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तां वृणत्यमन्योः पेयं ददानामृतेश्चत्रवः पराजितासो प्रणीन्तां खेम केम हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं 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 यतामनः मद्वरातः पुण्डरीकाक्षभवनः पद्माक्षमद्भोक्त्रश्च पद्मासनप्रपूजकारीं स्वाहा नमः चेष्णाय सहस्रुताय च संसृष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तां वृणत्यमन्योः पेयं ददानामृतेश्चत्रवः पराजितासो प्रणीन्तां खेम केम हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं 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 पद्मवाणी पद्मनः पद्मभूषणतत्परः पद्मवाणी पद्मोदः पुण्डरीकाक्षभवनः हरिं स्वाहा नमः चेष्णाय सहस्रुताय च संसृष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तां वृणत्यमन्योः पेयं ददानामृतेश्चत्रवः पराजितासो प्रणीन्तां खेम केम हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं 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 पावनः पवनात्मज भवनात्मज पवः परः परतरः पद्मः परमः परमात्मकारीं स्वाहा नमः चेष्टाय सहस्रुताय च संसृष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तां वृणत्यमन्योः पेयं ददानामृतेश्चत्रवः पराजितासो प्रणीन्तां खेम केम हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं ह्रीं पीताम्बरप्रियः प्रेमः प्रमुदः ब्रह्मपालकः प्रौढः प्रौढधनः प्रेतदोषः प्रेतनाशकारीं स्वाहा नमः चेष्टाय सहस्रुताय च संसृष्टं धर्मव्यं